हरि ओ नम सर्वेभ्य अद भाषा प्रवेश प्रथम भाग से नवपंचाशत्तमकक्षा स्वागत गतकक्षाया पुनस्मरण गतकक्षायां केषाञ्चन अव्ययानां वयं अध्ययनं कृतवन्तः यथा किन्तु निश्चयेन प्रायशः खलु अपेक्षया किन्तु इट मीन्स बट एंड निश्चयेन सर्टेनली एंड प्रायशः probably and kalu is it something like va and apekshaya is used to compare things. So this is what we have seen and agre tadanugunam abhyasam api vayam kritavantah pustaka abhyasam agre bhasha pravesha prathama bhage bhagam iti svikurmaschet eteshu visheshu kevalam kechana vishayah eva atra avasishtah santi यथा एका विभक्तिः तथैव तत्र ऐकस्य प्रत्ययस्य पाठः तथा सप्तककाराः अनन्तरं अन्येषाम् अव्ययानाम् अध्ययनम् इत्येवं तत्र पाठः न्यूनः अस्ति अवशिष्टपाठः सो इदानीम् अस्मिन् क्रमे अग्रिमः विषयः अस्माभिः स्वीक्रियते तृतीया विभक्तिः इति सो यथापूर्वं विभक्तिपाठे वयं जानी यथा पूर्वं वयं प्रथमं विभक्ति रूपाणि वयं पश्यामः तदनन्तरं वयं तस्याः विभक्तेः प्रयोगाः के सन्ति अनन्तरं अभ्यासः अनन्तरं पुस्तकं प्रति वयं गच्छामः तथैव अत्रापि तृतीया विभक्तेः रूपाणि वयम् एकवारं पश्यामः क्षम्यताम् अत्र टैटल् देर् इस् इट् इस् सेड् अस् चतुर्थ इट् इस् एक्चुलि तृतीया I forgot to change that. So let us see the as usual the ajanta shabdanam rupani vayam pashyamaha. Atharetha purvam antima varna anugunam pratipadikasya antima varna anugunam anantaram linga anugunam tatheva tatra vachana anugunam cha vibhakti rupani ekavaram pashyamaha. Punaha akaranta pumlinga rama shabdasya rupani bhavanti ramena ramaphyam ramaihi पुनः इकारांत पुंलिंग कविशब्दस्य कविना कविभ्यां कविभिः उकारांत पुंलिंग गुरुशब्दस्य गुरुना गुरुभ्यां गुरुभिः अनन्तरं रकारांत पुंलिंग पितृशब्दस्य पित्रा पितृभ्यां पितृभिः अनन्तरं स्त्रीलिंगे आकारांत सीता शब्दस्य सीतया सीताभ्यां सीताभिः अनन्तरम् इकारान्त मतिशब्दस्य मत्या मतिभ्यां मतिभिः अनन्तरम् ईकारान्त नदीशब्दस्य नद्या नदीभ्यां नदीभिः अनन्तरम् ईकारान्त श्रीशब्दस्यापि श्रिया श्रीभ्यां श्रीभिः अनन्तरम् उकारान्त धेनुशब्दस्य धेन्वा धेनुभ्यां धेनुभिः अनन्तरम् ओकारान्त वधूशब्दस्य वध्वा वधूभ्यां वधूभिः अनन्तरं रकारान्त मातृशब्दस्य मात्रा मातृभ्यां मातृभिः तथैव नपुंसकलिङ्गे अकारान्त वनशब्दस्य वनेन वनाभ्यां वनैः अनन्तरम् इकारान्त वारिशब्दस्य वारिणा वारिभ्यां वारिभिः अनन्तरम् उकारान्त वस्तुशब्दस्य वस्तुना वस्तुभ्यां वस्तुभिः सेवं वयं रूपाणि एकवारं पठामः अत्र ज्ञातव्यः विषयः इत्युक्ते अत्र सर्वदा द्वितीया विभक्तेः क्षम्यतां द्विवचनरूपं यदस्ति अत्र तस्य रूपं तु चतुर्थी वा पञ्चमी विभक्तिवत् तस्य रूपं भवति यथा पञ्चमी विभक्तिः रूपं भवति चतुर्थी विभक्तिः रूपं भवति तथैव तृतीया विभक्तेः रूपमपि तथैव भवति अत्रापि तत्रापि रामाभ्यां कविभ्यां गुरुभ्यां पितृभ्याम् अत्रापि रामाभ्यां कविभ्यां गुरुभ्यां पितृभ्यां कथं भवति इत्युक्ते सर्वदा प्रातिपदिकात् परं भ्याम् इति योजनेन द्विवचनरूपं निर्मीयते अतः कवि इति प्रातिपदिकं कवि प्लस् भ्यां कविभ्यां गुरु इति प्रातिपदिकं गुरु प्लस् भ्यां गुरुभ्याम्
अनन्तरं पितृ इति प्रातिपदिकं पितृ प्लस भ्यां पितृभ्यां एवं रूपाणि भवन्ति। तथैव स्त्रीलिङ्गे अपि सीता सीताभ्यां मति मतिभ्यां नदी नदीभ्यां श्री श्रीभ्यां धेनु धेनुभ्यां वधु वधुभ्यां मातृ मातृभ्यां अनन्तरं नपुंसकलिङ्गे अपि वारि वारिभ्यां वस्तु वस्तुभ्यां। अत्र रामशब्दं तथा वनशब्दमपि अहं त्यक्तवान् यतः अकारान्तपुंलिङ्गे नपुंसकलिङ्गे तत्र प्रातिपदिक अन्तिमवर्णस्य अन्तिम अच्वर्णस्य दीर्घता भवति यथा रामाभ्याम् अनन्तरं वनाभ्यां केवलं प्रातिपदिकमेव न भवति प्रातिपदिकं अनन्तरं अन्तिमवर्णस्य दीर्घत्वं भवति अतः रामाभ्यां वनाभ्याम् इति रूपं। तस्मात् परं अन्येभ्यः शब्देभ्यः साक्षात् प्रातिपदिकं प्लस् भ्याम् इति भवति द्विवचने। परन्तु एतत् रूपं तु पञ्चमी अत्र पश्यामश्चेत् तृतीया चतुर्थी पञ्चमी एतासां विभक्तीनां द्विवचनरूपाणि समानानि भवन्ति इति जानीमः। तथैव बहुवचनमिति पश्यामश्चेत् रामैः अनन्तरं वनैः अत्र एते विना अन्ये शब्दाः ये सन्ति तेषाम् एकवारं पठामः। अत्र तेषां सर्वेषामपि एवमेव भवति प्रातिपदिकं प्लस् भिः इति बहुवचने भवति यथा द्विवचने प्रातिपदिकं प्लस् भ्यां भवति तथैव बहुवचने प्रातिपदिकं प्लस् भिः इति भवति अतः कवि इति प्रातिपदिकं कवि प्लस् भिः कविभिः इति बहुवचनरूपं तथैव गुरु इति प्रातिपदिकं गुरु प्लस् भिः गुरुभिः पितृ पितृ प्लस् भिः पितृभिः अनन्तरं सीता सीताभिः मति मतिभिः नदी नदीभिः श्री श्रीभिः धेनु धेनुभिः वधु वधुभिः अण्ड् मातृ मातृभिः अनन्तरं वारि वारिभिः वस्तु वस्तुभिः एवं रूपाणि भवन्ति। पुनः अकारान्त इत्युक्ते ह्रस्वकारान्त पुंलिङ्ग नपुंसकलिङ्गशब्दयोः अन्ते ऐः इति भवति रामैः वनैः इति रूपं तदेकवारं स्मर्तव्यम् अस्माभिः। तद्विना अन्यत्र सर्वत्रापि भ्यां भिः इति प्रातिपदिकात् भवति इति ज्ञातव्यं। तथैव एकवचने कथं भवति इत्युक्ते एकवचनस्य रूपाणि एव भिन्नानि भवन्ति तद् स्मरणेन एव भवति। उदाहरणं पुंलिङ्ग अकारान्त पुंलिङ्गे रामेण इकारान्ते कविना अनन्तरं गुरुणा अनन्तरं पित्रा अनन्तरं तथैव स्त्रीलिङ्गे सीतया मत्या नद्या श्रीया धेन्वा वध्वा मात्रा अनन्तरं नपुंसकलिङ्गे वनेन वारिणा वस्तुना एवं रूपाणि भवन्ति। तत्र सूक्ष्मं किमपि नास्ति साक्षात् स्मर्तव्यमेव भवति। अत्र इतोपि एकः विषयः वर्तते अत्र केषुचित् रूपेषु अन्तिमवर्णः इत्युक्ते अन्तिमवर्णौ नकारः अनन्तरम् अकारः भवति अत्र रामेण कविना गुरुणा एतेषाम् अन्ते न न न इति भवति। यत्र न इति भवति तत्र णत्वं भवेत् इत्युक्ते णत्वम् इत्युक्ते यत्र तस्मिन् तस्य वर्णस्य तस्मात् वर्णात् पूर्वं यत्र रेपः वा षकारः वा भवति तत्र णत्वं भवति इति जानीमः। अतः यत्र न इति भवेत् तत्र प्रायशः णत्वमपि भवेत् अतः एकवारं णत्व तत्र भवति वा न वा इति चिन्तनीयम्। अतः रामेण इत्यत्र रेफनिमित्तमस्ति अतः नकारस्य णत्वं भवति अतः रामेण इति रूपं भवति। पुनः अत्र वनं स्वीकुर्मश्चेत् वनेन इति भवति अत्र णत्वनिमित्तमेव नास्ति अतः साक्षात् वनेन इति तालव्यनकारः भवति। पुनः अत्र वारिणा इति स्वीकुर्मश्चेत् पुनः तत्र रेफात् परं नकारः आगच्छति अतः नकारस्य णत्वं भवति अतः वारिणा इति रूपं भवति। परन्तु अत्र कविना इत्यत्र न भवति अतः तत्र णत्वनिमित्तमेव नास्ति। पुनः गुरुणा इत्यत्रापि णत्वं भवति अतः अत्र रेपः निमित्तं भवति अतः गुरुणा इति णत्वं। पुनः अन्यत्र यथा यदि यत्र णत्वनिमित्तं यत्किमपि भवति तर्हि न तालव्यनकारस्य णत्वं भवति इति
ज्ञातव्यं सो तावदेव अत्र स्मर्तव्याः विषयाः सो होप यू आर एबल टू फॉलो इट अप सो मे बी आई विल ओपन अप फॉर शॉर्ट क्वेश्चन एंड आंसर इफ यू हैव एनी क्वेरीज वी कैन क्लारीफाई देम देयर ओके सर्वनाम शब्दानां रूपाणि एवं भवन्ति एतत् शब्दस्य पुंलिंगे एतेन एताभ्याम एतैः पुनः स्त्रीलिंगे एतया एताभ्याम एताभिः एंड नपुंसकलिंगे एतेन एताभ्याम एतैः पुनः तत्शब्दस्य तेन ताभ्याम तैः अनन्तरं तया ताभ्याम ताभिः तेन ताभ्याम तैः स्त्रीलिंगे तथा नपुंसकलिंगे च अनन्तरं किं शब्दस्य पुंलिंगे केन काभ्याम कैः स्त्रीलिंगे कया काभ्याम काभिः नपुंसकलिंगे केन काभ्याम कैः अनन्तरं भवत् शब्दस्य भवता भवद्भ्याम भवद्भिः स्त्रीलिंगे भवत्या भवतीभ्याम भवतीभिः अत्र पुनः नदीवत् भवति भवत् भवति स्त्रीलिंगे स्त्रीलिंगे नद्या नदीभ्याम नदीभिः तथैव भवत्या भवतीभ्याम भवतीभिः सर्वशब्दस्य सर्वेण सर्वाभ्याम सर्वैः सर्वया या सर्वया सर्वाभ्याम सर्वाभिः सर्वेण सर्वाभ्याम सर्वैः अनन्तरम् अस्मत् शब्दस्य मया आवाभ्याम अस्माभिः अत्र त्रिषु लिंगेषु अपि समानानि रूपाणि मया आवाभ्याम अस्माभिः मया आवाभ्याम अस्माभिः मया आवाभ्याम अस्माभिः पुनः इष्मत् शब्दस्यापि त्वया युवाभ्याम इष्माभिः त्वया युवाभ्याम युष्माभिः त्वया युवाभ्याम युष्माभिः पुनः अत्र ज्ञातव्याः विषयाः इत्युक्ते सर्वदा एतत् तत् किं शब्दानां समानानि उच्चारणानि भवन्ति यथा एतेन एताभ्याम एतैः तेन ताभ्यां तैः केन काभ्यां कैः तथैव नपुंसकलिङ्गे अपि समानानि रूपाणि भवन्ति सो सर्वदा तृतीयाविभक्तेः रूपाणि पुंलिंगे अपि नपुंसकलिंगे अपि समानानि भवन्ति सेतेन एताभ्याम एतैः तेन ताभ्यां तैः केन काभ्यां कैः पुनः स्त्रीलिंगे एतया अत्र सीतया तथा भवति एतया एताभ्याम एताभिः तया ताभ्यां ताभिः कया काभ्यां काभिः पुनः अत्र सर्वशब्दस्य सर्वा इति रूपं भवति स्त्रीलिंगे अतः सीतावत् भवति सर्वया सर्वाभ्यां सर्वाभिः पुनः पुंलिंगे नपुंसकलिंगे अपि रामशब्दवत् भवति सर्वेण सर्वाभ्यां सर्वैः सर्वेण सर्वाभ्यां सर्वैः नपुंसकलिंगे पुनः अस्मत् शब्दस्य अस्मत् शब्दस्य अपि रूपाणि समानानि भवन्ति तथैव अत्रापि द्विवचनरूपाणि पञ्चमविभक्तिवत् तथैव चतुर्थीविभक्तिवत् वा भवन्ति अत्र तृतीया चतुर्थी पञ्चमी एतेषु द्विवचनरूपाणि समानानि भवन्ति अस्तु एतावदेव अत्र स्मर्तव्यं भवति सो अत्र प्रश्नाः सन्ति वा द्विवचनम् इफ देयर इज नो लिंगभेद इट इज कॉमन फॉर ऑल द थ्री इन ऑल द एतत् तत् एवरीथिंग यस यस एतावत् पर्यन्तं रूपाणि वयं दृष्टवन्तः विभिन्नशब्दानां रूपाणि तृतीयाविभक्त्या विभक्त्या कथं भवति इति दट्स् आल् फार् टुडे थेङ्क् यू आल् फार् वाचिङ्ग् दिस् वीडियो आन्लैन् इफ् देर् आर् एनी क्वश्चन्स् आर् इफ् यु वाण्ट् इण्टराक्ट् वित् टीचर्स् आर् स्टुडेण्ट्स् प्लीस् लागिन् टु फोरम् दार् संस्कृत् डाट् टुडे हार् यु केन् इवन् जायिन् अवर् टेलिग्राम् ग्रूप् केन् फैन् द लिङ्क् इन् द कोर्स् पेज् and subscribe to this channel Sanskrit Dot Today to watch more videos like this and share this video with your friends and interested people or group and if there are any suggestions or feedback about this session or the series please post them in the comment section below and finally click on the like button of this video if you like this thank you for watching this video and let us meet in the next session dhanyawadah